विषयेच्छम् जातानन्दाश्रपुलकमत्यच्छम् सीतापतिदूतात्यम् वातात्मजमत्यभावये हृद्यम् तरुणारुणमुखकमलम् करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरादिगमम् अम्बुजदलविपुललोचनोदारम् कम्बुगलमनिलादिष्टम् बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षम् दानवकुलकुमुररविकरसदृशम् दीनजनावनदीक्षम् पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रम् यः पठति पञ्चरत्नाख्यम् चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय
स्वास्थाय दुःखक्षयकरो